श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्देयं कामश्वपुरुषानहम्। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। अश्वपूर्वां व्रतमद्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपवे श्रीर्मार्देवी जुषताम्। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। कांस्मस्थितां हिरण्यप्राकारां आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवे श्रियम्। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देव जुष्टामुदरां तां पद्मिनीं शरणमहं प्रपदे अलक्ष्मीर्मे नश्यतां त्वावृणे। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। आदित्यवर्णे तपसोऽधिजातो वनस्पतव रक्षोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च भया लक्ष्मीः। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतो सुस्मिराष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। क्षुप्तिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्णोदमि गृहात्। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। गन्धद्वारां दुरादर्शां नित्यपुष्टां करिशिनीं ईश्वरीं सर्वभूतानां तामिहोपवे श्रियम्। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। मनसः काममाकूति वाच सत्यमशिमहि पशूनां रूपमन्नस्य महि श्रियश्रेतां यशः। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। कर्दमेन प्रजाभूता मयि सम्भव कर्दमं श्रियं वासमे कुले मातरं पद्ममालिनीम्। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। अपसृजन्तु स्निग्लानि चिक्लितवस्मे गृहे निचदेवी मातरं श्रियं वासमे कुले। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। आर्द्रामेकरिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं कावोदयासुस्मान् विन्देयं पुरुषानहम्। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। यः शुचि प्रयुक्तो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चञ्च श्रीकामः सततं जपेत्। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमो नमः।